या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमामाद्याय जगद्व्यापिनीम् वीणापुस्तकधारिणीम् अभयदाम् चाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम् वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। सम्प्रति महाकवेः कालिदासस्य रघुवंशः महाकाव्यस्य प्रथमसर्गस्य अध्ययनं प्रचलति। एकोनविंशतिः वर्गाः समाप्ताः। अद्य 20तमः वर्गः अस्ति। एतावत्पर्यन्तम् 38 श्लोकानाम् अध्ययनम् अस्माभिः कृतम्। सम्प्रति सुदक्षिणादिलिपयोः सन्ततिः नास्ति। सन्तानप्राप्त्यर्थं किमपि उपायं करणीयम् इति विचिन्त्य तौ दम्पती कुलगुरोः वसिष्ठस्य आश्रमं प्रति गच्छन्तः। मार्गे तयोः अनुभवः कथमासीत् इति कविः वर्णयति। आदौ ब्रह्माणं सम्पूज्य पवित्रौ भूत्वा तौ दम्पती प्रयाणम् आरभते। तयोः रथं कीदृशमासीत् इति कविः वर्णयति। स्निग्धगम्भीरनिर्घोषम् इति। स्निग्ध इत्युक्ते मधुर गम्भीर स्वरं ध्वनिः उत्पादयन् सः रथः गच्छति। कीदृशः तस्य ध्वनिः आसीत् इति कविः वदति। मेघकालीन वर्षाकालिक मेघ यदा गर्जनं करोति तादृशं तस्य ध्वनिः आसीत् इति। रथे उपविष्टौ तथा रथम् उपविष्टौ सुदक्षिणादिलिपौ कथं दृश्यते इत्यपि कविः वदति। यथा मेघम् आरूढौ विद्युल्लता अथा सौदामिनी तथा ऐरावत च विद्यमानौ स्तः तादृशमेव तौ सुदक्षिणादिलिपौ विद्यमानौ स्तः इति। अनन्तरं आश्रमं प्रति गच्छन्तः अतः आश्रमवासिनः पीडा मा भूत् बाधां न भवेत्। अनेन कारणेन स्वाभ्यां सह न्यूनान् अनुचरान् एव स्वीकृत्य तौ दम्पती गच्छतः। परन्तु तयोः विशेषेण प्रभावेण विशेषेण तपसा सेनया आवृत्तो इव तौ दृश्येते। तयोः प्रभावः तादृशः आसीत्। अतः सम्यक् समस्ता सेना एव तयोः ताभ्यां सह गच्छन् अस्ति इति दृश्यमाणः आसीत्। पुनः तस्य यथा गमनसमये वायुः कथमासीत् इति कविः वर्णयति। प्रकृतेः एक घटकाः इदानीं कविः वर्णयति। पवनः कीदृशः आसीत्। सुखस्पर्शाः। यदा वयं श्लोकं पठामः तर्हि तस्मिन् लिखा च सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणुत्समुत्किरणैः आधूतवनराजिभिः इति श्लोकम् अस्ति।
श्लोकः अस्ति। चतुर्भिः विशेषणैः कविना पवनं वर्णितः। आदौ सुखस्पर्शः येषां ते बहुवचने अस्ति अत्र। सुखं स्पर्शं येषां ते सुखस्पर्शाः तैः। त्वचे किञ्चित् सुखस्य अनुभवं भवति। पवनः किञ्चित् शीतलम् अस्ति, मन्द गत्या प्रभवति, वहति। अनेन सुखस्य अनुभूति भवति। तर्हि सुखस्पर्शः वायुः अस्ति। पुनः कीदृशः वायुः आसीत्? शालनिर्यासगन्धिभिः। शालवृक्षतः रेजिन् इत्या निर्यास या वदामः, तेन गन्धेन युक्तः सः पवनः, ते पवनैः ते तौ दम्पती सेव्यमानौ स्तः इति कविः वदति। पुनः पुष्पणे रेणुत्किरैवातैः। पुष्पाणां परागः उत्किरन्ति तादृशैः पवनैः तौ दम्पती सेव्यमानौ स्तः इति वदति। पुनः आधूत वनराजिभिः। वनानां राजयः वनराजिः इति समूहः, वृक्षाणां समूहः इति वक्तुं शक्नुमः। तान् वृक्षान् ईषत् कम्पयितृभिः, किञ्चित् कम्पनं कारयित्वा तौ पवनः वाति इति कविः वदति। इदानीं गतवर्गे अस्माभिः 37 तथा 38 श्लोकयोः अध्ययनं कृतवन्तः। तस्मिन् मा भूदाश्रमपीडेति परिमेयः पुरस्सरौ अनुभावविशेषात्तु सेना परिवृताविव इति तौ दम्पती दृश्येते। पुनः पवनस्य वर्णनं कृतं। सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणुत्किरैर्वातैः आधूत वनराजिभिः। चतुर्भिः विशेषणैः पवनं वर्णितः कविना। अद्य वयं 49 श्लोकस्य तथा 40 श्लोकयोः अध्ययनं कुर्मः। 24 न 40, क्षम्यताम्, अहं शेर् करोमि। दृश्यते वा? करपत्रं दृश्यते खलु? दृश्यते। अस्तु। इदानीम् आदौ त्वचे सुखम् अनुभूतवन्तौ तौ दम्पती पवनैः सेव्यमानौ स्तः। सः पवनः त्वचं सुखम् ददाति इति। त्वचे सुखं ददाति। इदानीं ध्वनिः कीदृशः श्रूयते? इतस्ततः ध्वनिः आगच्छति खलु। तर्हि कीदृशः ध्वनिः आसीत् तस्मिन् तयोः मार्गे? मनोभिरामशृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनिः केका द्विधा भिन्नाः शिखण्डिभिः। मनोभिरामशृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनिः केका द्विधा भिन्नाः शिखण्डिभिः। मनोभिराम शृण्वन्तौ रथनेमि स्वनोन्मुखैः षड्ज एका द्विधा भिन्ना शिखण्डिभिः इति कविः वदति। मार्गे यदा तयोः रथं गच्छति, पूर्वस्मिन् श्लोके अस्माभिः अधीतं यत् वर्षाकालिकमेघसदृशं गर्जनं तस्य आसीत्
स्वस्य रथस्य ध्वनिः आसीत्। तेन सम्भ्रान्ता मयूराः उन्नतमुखाः सन्तः केकारवः कुर्वन्ति। तौ के मयूराः चिन्तयति सत् वर्षाकालः एव आगच्छति, यतोहि मेघगर्जनं सादृशं भवति तस्य रथस्य ध्वनि। अतः केकाः मयूराः आरम्भाः। कीदृशाः केकाः आसन्? षड्जसंवादिनीः। षड्ज इति कश्चित् ये सङ्गीतज्ञाः सन्ति ते जानीयुः। अस्माकं सङ्गीतशास्त्रे षट् स्वराः सन्ति। षडज, धैवत, मध्यम एतादृशाः षड् स्वराः सन्ति। यदा वयम् इदानीं पश्यामः चेत् सा रे ग म प ध नि सा इति वयं वक्तुं शक्नुमः। अत्र षड्ज इत्युक्ते सा इति अहं चिन्तयामि। मया कुत्रापि अधीतं सा इति षड्ज। यदा आदौ वयं सर्गं यथा हिंदी भाषायां सर्गम इति वयं वदामः, सा रे ग म प ध नि सा, तर्हि सा यदा वयम् आरम्भं कुर्मः तथा सा इति अन्ते अपि भवति। तयोः यमयोः मध्ये भेदः भवति। सा रे ग म प ध नि सा एकं न्यूनं भवति, एकम् उच्चैस्वरे भवति। यमयोः इत्युक्ते पिच् मध्ये किञ्चित् भेदः भवति। तथि ये केकाः सन्ति, कीदृशाः केकाः सन्ति? द्विधा भिन्नाः। सो टू टाइप्स ऑफ सा। षडज संवादिनी केकाः ते मयूराः कुर्वन्ति। The actually Shadaja or voice or the note has been compared with the voice of the Mayura, the peacock. Say the Mayuraha kekam kurvanti. Tesam kekaravaha kekaha iti uchyante. यथा कोकिलस्य पंचमः स्वरः इति वयं जानीमः, तादृशमेव मयूराः केकाः कुर्वन्ति। षड्जस्वरेण केकाः कुर्वन्ति। अतः द्विधा भिन्ना षड्जस्वरेण इति केकाः कुर्वन्ति इति तौ शृण्वन्तौ तौ दम्पती मार्गे गच्छन्तौ स्मः इति कविः वदति। सामान्य रूपेण सामान्य अर्थः श्लोकस्य अयमस्ति। अस्तु, अस्य पदच्छेदः कोऽपि संशयः अस्ति वा? श्लोके किमपि न अवगच्छन्ति चेत् कृपया वदेयुः। अहं संगीतज्ञ नास्मि, अतः संगीतविषये बहु ज्ञापयितुं न शक्नोमि। अतः यदा मया कुत्रापि पठितं तस्मात् एव अहं वदामि। तक्षा भगिनी, हाँ वदतु। भवान् सिकड्डिभिः अर्थं किं? मयूराः, मोर। अच्छा, केकाः मयूराः एव कुर्वन्ति खलु। इदानीं दीपक महोदय, भवान् कृपया पदच्छेदः करोतु। अन्म्यूट् भूत्वा वदतु। मनः अभिरामाः शृण्वन्तौ रथनेमिस्विन उन्मुखैः षड्संवादिनीः केका द्विधा भिन्नाः शिखण्डिभिः। अत्र मनोभिरामः समस्तपदमस्ति। मनसः अभिरामः तथा मनोहराः, मनस्सु आनन्दं जनयति तादृशाः। अत्र रथनेमि स्वनोन्मुखैः। रथनेमि स्वनः इत्युक्ते रथस्य चक्राणां ध्वनिः।
उन्मुखैः इत्युक्ते उन्नतमुखैः, षड्ज संवादिनीः, केका द्विधा भिन्नाः शिखण्डिभिः। शिखण्डी इत्युक्ते मयूरस्य मस्तके यत्किमपि मयूरपिच्छा छत्रम भवति, छत्रम कल्गी આપણે ગુજરાતીમાં पिच्छ કહીએ पिच्छ મયુરપિચ્છ, પિચ્છ પૃષ્ઠ ભવति, કલ્ગી આપણે માથે કહીએ ને, મયુરના માથે કલ્ગી बरोबर હોય। है। मयूरस्य मस्तके यत्किमपि कलगी कलगी पुच्छं, शिरस्त्राण शिरस्त्राणं यत्किमपि, तामेव शिखण्डी, शिखण्डः यस्य अस्ति इति शिखण्डी, शिखण्डी इनि प्रत्ययान्तशब्द, तद्धितान्तशब्दः, तर्हि शिखण्डिन् इति प्रातिपदिकं भवति। अस्तु, दक्षा भगिनी अस्मिन् श्लोके विद्यमाना विभक्तयः सन्धयः कृपया वदतु। नामर्धः अपि शिखण्डी इति उद्यते खलु महोदय? विराम किम् उक्तवती भगिनी? प्रश्नः? नामर्धः यः तो अस्मिन् अर्थे तो शिखण्डी इत्युक्ते मयूराः। अस्तु अस्तु महोदय, धन्यवादः। मनोभिरामाः इति प्रथम विभक्ति बहुवचने अस्ति। न विभक्ति न, सन्धिः, सन्धयः सन्धय, अच्छा सन्धय। मनः अभिरामः, मनो आगच्छति तर्हि मन विसर्गस्य उत्वं भवति। मनो अभिरामः शृण्वन्तो रथे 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 रथनेमि स्वनोन्मुखैः। अच्छा, उन्मुखैः रथनेमिः वनोन्मुखैः। न न न न न न न ध्यानेन पश्यन्तु। अन्य कोऽपि मा वदतु कृपया, अन्य कोऽपि मा वदतु। क्षम्यतां महोदय। रथेन रथेन मिस्वनो न न न, रथ नेमि स्वन, रथ नेमि स्वन उन्मुख स्वन अधिकम् उन्मुखः। वृद्धि भवति। न न न, का सन्धिः? रथेन मिस्वन, न न, रथेन इति पश्यतु, अतिनि त्यजतु। स्वन अधिकम् उन्मुखैः, स्वन अधिकम् उन्मुखैः, का सन्धिः अस्ति अत्र? अकार उकारयोः मिश्रणेन का सन्धिः भवति? ओकार भवति, उकारस्य ओकार भवति। हाँ, सन्धिः का? सन्धेः नाम किम्? गुणसन्धि भवति। हाँ, उत्तमम्। मुखैः षडञ्ज संवादिनीः, संवादिनीः, केका विसर्गस्य लोपः भवति। द्विधा भिन्नाः शिखण्डिभिः, शिखण्डिभिः। इदानीं अस्मिन् सन्धिः नास्ति। अत्र पश्यतु, रथनेमि स्वन अधिकम् उन्मुखैः, गुणादेश, गुणसन्धिः। मनः अधिकम् अभिरामाः, विसर्गस्य उत्वं गुणादेश पूर्वरूपसन्धिः। अत्र कुत्रचित् मनोभिराम इति पदमपि दृश्यते, अवग्रहचिह्न विहाय इति अपि दृश्यते। कुत्रचित् मनो अभिराम इति अवग्रहेण सह अपि दृश्यते। मया किञ्चित् सम्यक् अवगन्तुं भवति अनेन विसर्गेण सह स्वीकृतम्। अस्तु, अत्र सामान्यार्थः पश्यतु।
सुदक्षिणादिलिपयोः रथस्य गमनं श्रुत्वा मयूराः स्वमुखानि उद्गतानि कृतवन्तः। उन्मुखाः सन्तः केकाः कुर्वन्ति। उन्मुखाः उन्नतमुखाः। तेषां कर्णप्रियाः शुद्धविकृतभेदेन द्विप्रकाराः षड्जस्वरेण समानाः केकाः शृण्वन्तौ तौ दम्पती गुरोः वसिष्ठस्य आश्रमं गतवन्तौ। अवगच्छन्ति वा? रथस्य गमनं रथनेमि स्वनः श्रुत्वा मयूराः किञ्चित् सम्भ्रान्ताः भवन्ति। मयूराः चिन्तितवन्तः यत् वर्षाकालः आगच्छति, अनेन मेघगर्जनं करोति। अनेन कारणेन ते मयूराः उन्मुखाः सन् केकाः कुर्वन्ति इति अस्य श्लोकस्य अर्थः। कीदृशीः केकाः सन्ति? अत्र षड्जसंवादिनीः केकाः, तथा षडजस्वरः सदृशेन इति केकाः ते कुर्वन्ति इति अर्थः। पुनः कीदृशीः केकाः? द्विधा भिन्नाः केकाः। यथा पूर्वं मया ज्ञापितं यत् षडजस्वरस्य शुद्ध तथा विकृतस्वरः भवति, पिच् यमः भवति। अनयोः भेदेन द्विधा भिन्ना केकाः इति उक्तं कविना इति अहं चिन्तयामि। शिखण्डिभिः मयूरैः। इदानीं भुवनेश्वरी भगिनी कृपया भावार्थः पठतु। महोदय नमस्कारः महोदय। नमस्कारः, स्वागतम्। रथनेम्योः प्रदेहे from the periphery of a wheel उत्थितं ध्वनिम् आकर्ण्य तं मेघस्वनं thundering of clouds मन्यन्ते मयूराः तथा सम्भ्रान्ताः ऊर्ध्वमुखाः ते मयूराः हर्षेण केकारवं कुर्वन्ति। ताः केकाः षड्जस्वरेण तुल्याः भवन्ति। तादृशीं वाणीं निशाम्यन्तौ तौ दम्पती प्रयातौ इत्यर्थः। उत्तमम्। अवगन्तुं शक्नोति वा? आम् महोदय। अवगच्छति वा? आम् महोदय। अस्तु, षड्ज संवादिनीः। षड्ज इत्युक्ते कथं षड्जस्य नाम भवति, नामधेयं कथम् आगच्छति? नासा कण्ठा मुरस्तालु जिह्वा दन्ताश्च संस्पृशन्। So touching all these vocal cords, षड्ज संजायते यस्मात् तस्मात् षड्ज इति श्रुतः। नासा कंठ मुरस्तालु जिह्वा दन्ताश्च संस्पृशन् षड्भ्यः संजायते यस्मात् तस्मात् षड्ज इति श्रुतः। So षड्भ्यः संजायते इति षड्जः। So originating from 6 places, षड्भ्यः संजायते इति षड्जः। षड् षष् अधिकं ज इति कश्चित् प्रत्ययः, जायते इति तस्य किञ्चित् रूपभेदः। षष् अधिकं ज, षड्भ्यः षड्ज इति रूपं भवति। सप्तस्वराः निषाद ऋषभ गान्धार षड्ज मध्यम धैवत पंचमाः, एते स्वराः भवन्ति। तर्हि षड्ज संवादिनीः तादृशीः केकाः केकारवः कुर्वन्तः ते मयूराः सन्ति। अस्तु, इदानीं वाक्यविश्लेषणं तथा विभक्तयः पश्यामः।
आशुतोष महोदय, भवान् प्रयतते वा? वाक्यविश्लेषणम् अस्मिन् श्लोके किं क्रियापदं तथा पदानां विभक्तिः का इति वक्तव्या। एतस्मिन् श्लोके क्रियापदम् अस्माभिः शृण्वन्तो अध्याहर्तव्यम्। क्रियापदम् अध्याहर्तव्यम्। पूर्वस्यां श्लोकात् जग्मतुः, तौ जग्मतुः। कः और कौ जग्मतुः। इदानीं केवलं विश्लेषणं करणीयम्, आकाङ्क्षा न। जग्मतुः इति क्रियापदम् अस्माभिः अध्याहर्तव्यम्। द्वितीया नास्ति। अस्ति अस्ति, ध्यानेन पश्यन्तु। क्रियापदं जग्मतुः, प्रथमाविभक्तौ कानि कानि पदानि सन्ति? प्रथमाविभक्तौ मनोभिरामाः, बहुवचन न। अन्य कोऽपि मा वदेयुः कृपया। Let one person try. If he can't, then we will definitely help him or her. But मध्ये मध्ये न वक्तव्यम्। शिखण्डिभिः तृतीया। So what about other Tritiya Vibhakti? Can you find any other Tritiya Vibhakti? रथेन स्वनोन्मुखैः रथ नेमि स्वनोन्मुखैः तृतीया। and शिखण्डिभिः तृतीया बहुवचन। So यथा अस्माभिः पूर्वम् अध्याहृतं तौ इति प्रथमा विभक्तौ इति भवति द्विवचने। तस्य विशेषणमपि भवन्ति शृण्वन्तौ, प्रथमा विभक्ति द्विवचनौ। तौ दंपती शृण्वन्तौ गच्छतः इति तौ तौ शृण्वन्तौ इति प्रथमा विभक्तौ आगच्छति। इदानीं द्वितीया विभक्ति वदतु। शृण्वन्तो द्वितीया विभक्ति न न न, प्रथमा विभक्तौ द्विवचने एव भवति। शृण्वन् शृण्वन्तौ शृण्वन्तः। और तो कोई द्वितीय नहीं दिखती है। आप क्वेश्चन करिए। जगमतुः, जगमतु को क्वेश्चन करिए। कौ जगमतुः, तौ दंपती जगमतुः। कीदृशौ अथवा कथं भूतो जगमतुः, शृण्वन्तौ जगमतुः। काः शृण्वन्तौ? Now when you ask the question in the द्वितीया विभक्ति, के काः शृण्वन्तौ जगमतुः। के काः स्त्रीलिंग शब्द, द्वितीया बहुवचनम। Now you can find the विशेषणानि। कीदृशीः के काः? मनोभिरामाः के काः। हाँ, षड्ज संवादिनीः के काः, द्विधा भिन्नाः के काः। सो द्विधा इत्युक्ते अस्मिन् पदे केवल अव्ययपदम् अस्ति, भिन्नाः इति आगच्छति द्वितीया विभक्तौ बहुवचने। तर्हि कानि कानि पदानि अस्माभिः स्वीकृतं? मनोभिरामाः के काः, षड्ज संवादिनीः भिन्नाः। इदानीं तृतीया विभक्तौ अस्माभिः पूर्वं दृष्टं रथनेमि स्वनोन्मुखैः शिखण्डिभिः। तृतीया विभक्ति अस्ति। If you are in doubt, ask the question to the Kriyapadam and you will get all the answers. It's all are there. That is the reason we are doing the Vakya Vishleshana and Vibhakti. So you will have an
easy understanding of the sentence and you can do the anvaya properly. Right. रथनेमि स्वनोन्मुखैः अस्य अर्थः रथचक्राप्राप्ताभ्याम् उत्पन्नं ध्वनिं मेघध्वनिं मत्वा ते मयूराः ऊर्ध्वमुखाः अभवन् तादृशैः। रथनेमिः रथानां चक्राणां परिधिः, तस्मात् ध्वनिः यत् जायते तं ध्वनिं श्रुत्वा मयूराः सम्भ्रान्ताः, ते दृशाः मयूराः। रथनेमि स्वनोन्मुखैः शिखण्डिभिः मयूरैः द्विधा भिन्नाः शुद्धविकृतभेदेन द्विप्रकारकाः षडज ध्वनयः। Two types of shadaja, sa. In the sargam we say sa twice. So that is my understanding. I may be wrong because I don't know much about the music. So if anyone is there, please. विकृत भेदेन द्विधा भिन्नाः। So that's what I have told. One is a shuddha and maybe some another is not that shuddha, or there is some sort of a vikruti in that. So shuddha vikruta bhedena dviprakarakaah kekaah. Dvayoho yamayoho vibhajitaha. So having two pitch voice. So one is a lower pitch and one is a higher pitch. Shadja samvadinihi. Shadja sadrishihi. Shadbhyah sanebhyah jata iti shadjah. स्वर विशेषः शकार सा इति अस्मान् सर्गं भवति। सारे गम पधनि सा स्वा सा इति द्विवारं श्रूयते खलु। सा इति स्वरम् एव भवेत् अत्र इति अहं चिन्तयामि। षड्जेन सदृशिः षड्ज संवादिनीः। एकशः लघु अस्ति। एक दीर्घं पिच् तस्य दीर्घं भवति, उच्चैः भवति। मनोभिरामाः मनोहराः चित्तरञ्जकाः चित्तस्य कृते अनुकूलाः। केकाः मयूरवाणीः केकारवः। शृण्वन्तौ आकर्णयन्तौ लिसनिंग तौ जग्मतुः पदद्वयम् अस्माभिः अध्याहृतम्। अवगच्छन्ति वा? आम् महोदय। यदि शङ्काः अस्ति चेत् निश्चयेन प्रष्टव्याः। अत्र चित्रं पश्यतु, आकाङ्क्षा कथं भवति। अत्र एतपदि पश्यन्तु यत् विविधरङ्गे विविधवर्णैः इति क्रियमाणः अस्ति। अत्र रक्तवर्णः यदा दृश्यते इति क्रियापदम्, नीलवर्णः इत्यस्ति प्रथमा विभक्तीनि पदानि। अत्र ग्रीन् इत्युक्ते मनसि नागच्छति। हरितवर्ण सन्ति चेत् तृतीया विभक्तौ, पुनः हरितवर्ण अन्य हरितवर्ण अस्ति लाइट हरितवर्ण इति द्वितीया विभक्तौ इति पदानि सन्ति। अत्र पश्यतु शुकहरितवर्णम्। शुकहरितवर्णम्। धन्यवादः भगिनी, धन्यवादः। पश्यतु अत्र जग्मतुः। फर्स्ट क्वेश्चन टू डिटरमाइन द कर्ता ऑफ द अन्वयः। तौ जग्मतुः, तौ दंपती जग्मतुः। कीदृशौ अथवा कथं भूतौ जग्मतुः। शृण्वन्तौ जग्मतुः अथवा किं कुर्वन्तौ जग्मतुः। शृण्वन्तौ जग्मतुः। Now when you ask the second question, it gives the karma padam. Kaha shruvantou jagmatuhu. Ke kaha shruvantou jagmatuhu. Kidrishihi ke kaha. Dvidha bhinnaha ke kaha. Punah कीदृशीः केकाः। द्वितीया विभक्ति बहुवचनम् अस्ति अत्र नदी स्वरूपम्। मनोभिरामाः केकाः। पुनः कीदृशी केकाः
षड्ज संवादिनीः केकाः इति केकाः इति पदस्य विशेषणानि सन्ति। इदानीं तृतीया विभक्तौ करणकारणेन कैः केकाः कृताः, शिखण्डिभिः केकाः कृताः। पुनः कीदृशैः शिखण्डिभिः, रथनेमिस्वनोन्मुखैः शिखण्डिभिः केकाः कृताः इति अर्थः। आकांक्षाक्रमः पश्यतु अत्र। जग्मतुः, कौ जग्मतुः, तौ दंपती जग्मतुः। किं कुर्वन्तौ तौ जग्मतुः, शृण्वन्तौ। पुनः काः शृण्वन्तौ दंपती जग्मतुः, केकाः शृण्वन्तौ। कीदृशीः केकाः, द्विधा भिन्नाः केकाः, द्विप्रकाराः। कैः कृताः, शिखण्डिभिः। कीदृशैः शिखण्डिभिः, रथनेमिस्वनोन्मुखैः। पुनः कीदृशीः केकाः, षड्जसंवादिनीः। पुनः कीदृशीः केकाः, मनोभिरामाः केकाः। शृण्वन्तौ तौ दंपती गुरोः वसिष्ठस्य आश्रमं जग्मतुः। संपूर्णं श्लोकस्य अर्थः। जग्मतु अर्थं किं? गम इति धातोः लिट् लकारे प्रथम पुरुष द्विवचनं जगाम, जग्मतुः, जग्मुः इति रूपाणि। रामः वनं जगाम इति भवति खलु। लिट् लकारे प्रथम पुरुष द्विवचनं जग्मतुः। अन्वयः संपूर्णं पश्यतु। रथनेमिस्वनोन्मुखैः शिखण्डिभिः द्विधा भिन्नाः षड्जसंवादिनीः मनोभिरामाः केकाः शृण्वन्तौ तौ जग्मतुः। आशा भगिनी किञ्चित् विलम्बेन आगच्छति, भवती अवगन्तुं शक्नोति वा? अस्तु। अन्य कोऽपि अस्य अन्य किमपि प्रश्नः स्यात् चेत् निश्चयेन पृष्टव्यः। व्याकरणंशाः समासश्च पश्यामः। रथनेमिस्वनोन्मुखैः इति पदमस्ति। आदौ वयं तस्य भेदं कुर्मः। रथस्य नेमि, रथनेमिः षष्ठी तत्पुरुषसमासः। नेमि इत्युक्ते नेमि? परिधिः, परिधिः, हाँ। चक्रस्य परिधिः। The portion which touches the road, परिधि, circumference आङ्ग्लभाषायां। रथनेम्योः स्वनः, स्वनः इत्युक्ते ध्वनिः। रथनेमि स्वनः षष्ठी तत्पुरुषसमासः। स्वनः इत्युक्ते शब्दः, निर्ह्लादः, ध्वनिः, निर्घोषः। उन्मुखः इत्युक्ते उद्गतं मुखं येषां ते उन्मुखाः। उन्मुखम् उपरि मुखकृताः। उद्गतं मुखं येषां ते उन्मुखाः, बहुव्रीहि समासः। रथनेमि स्वनेन उन्मुखाः तृतीया तत्पुरुष समास। केन उन्मुखाः, रथनेमि स्वनेन उन्मुखाः, तैः इत्युक्ते तृतीया तत्पुरुष समासः। अकारान्त पुल्लिंग तृतीया बहुवचनं। फाइनल रूपं रथनेमि स्वनोन्मुखाः इति मुख इति पदं प्रातिपदिकं भवति। तस्य अकारान्त पुल्लिंग तृतीया बहुवचनं। यतोहि मयूर इति पदस्य विशेषणेन विशेषत्वेन आगच्छति। समासाः मया वर्णिताः। ये समासान् न जानन्ति कृपया भयं मास्तु, त्यजतु। एतावत् केवलं पदस्य विवरणं पश्यतु। समासाः अग्रिमे वयं पश्यामः। इदानीं शिखण्डिभिः। शिखण्डः मयूरपिच्छ अस्य अस्ति इति शिखण्डी, शिखण्डी इति शिखण्डिन् शब्दः, नकारान्त शब्दः।
पुल्लिंग तृतीया बहुवचनम शिखंडिन शब्दः शिखण्डः तीनी इत्यर्थे प्रत्ययान्त शब्दः आम् शिखण्डः इत्यर्थे मयूरपिच्छः मस्ते मयूराणां मस्तके पिच्छः अस्ति खलु तत् शिखण्डी इति शिखण्डः इति कथ्यते पृष्ठे भवति इति न मस्तके भवति क्राउन लाइक क्राउन शिखण्ड षड्ज संवादिनीः षड्ज सदृशीः षड्जेन संवादिन्यताः तृतीया तत्पुरुष समासः ईकारान्त स्त्रीलिंग द्वितीया बहुवचनम् तत्र षड्ज इति पदं कथं संजायते इति षष् अधिकं ज इति कश्चित् प्रत्ययः अस्ति तेन मिश्रणेन षड्ज इति भवति षड्भ्यः स्थानेभ्यः भवति तस्य जन्म तस्य उद्गमः भवति षड्भ्यः स्थानेभ्यः जायते इति षड्जः मनोभिरामाः मनसः अभिरामाः मनो अनुकूलाः षष्ठी तत्पुरुषः आकारान्त स्त्री द्वितीया विभक्ति बहुवचनम् अभि उपसर्गेण सह रम धातोः खञ् इति प्रत्ययः रुचिरः सुन्दरः अनुकूलः मनोहरः तानि पदानि सन्ति केकाः इदानीं केका इति पदस्य उत्पत्ति कथं भवति के इत्युक्ते मूर्धनि कायन्ति के कायन्ति इत्युक्ते ध्वनन्ति इति केकाः so which comes out of a murdha is basically the head that upper top of the murdha it's called murdha so the voice or the noise coming out of the murdha is called kekaha only the voice of the mayura or the peacock is called kekaha all cannot do the kekaha only the mayura can do the kekaha so ke kayanti iti kekaha आकारांत स्त्रीलिंग द्वितीया बहुवचनम् भिन्नाः आकारांत स्त्री द्वितीया बहुवचनम् तो हि विशेषणत्वेन आगच्छति केकाः इति पदस्य शृण्वन्तौ आकर्णयन्तौ श्रुश्रवणे इति धातोः शत्रुप्रत्ययस्य योजनम् तौ तकारांत तत्शब्दः सर्वनाम शब्दः प्रथमा द्विवचन पुल्लिंग शब्दः जग्मतुः गमृ गतौ धातोः कर्तरि लीटी परस्मैपदिनः प्रथम पुरुष द्विवचन रूपम् कर्तरि लिट् लकारे प्रथम पुरुष द्विवचनम् जग्मतुः इति प्रश्नः अस्ति वा एकवारं वयं श्लोकस्य पारायणं कुर्मः के कर्तुम् इच्छन्ति एकैकं सर्वे कुर्वन्तु शंकर महोदय आरंभं करोतु मनोभिरामाः शृण्वन्तौ रतनेमिस्वनोन्मुखैः षड्जसंवादिनीः केकाद्विधा भिन्नाः शिखण्डिभिः श्लोकस्य यदा उच्चारणं क्रियते चेत् किञ्चित् मनोभिरामाः शृण्वन्तौ रतनेमिस्वनोन्मुखैः षड्जसंवादिनीः केकाद्विधा भिन्नाः शिखण्डिभिः ध्यानेन शृण्वन्तु मनोभिरामः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्नाः शिखण्डिभिः ध्यानेन शृण्वन्तु अनेन अनन्तरं गायन्तु मनोभिरामाः शृण्वन्तौ रतनेमिस्वनोन्मुखैः स्वनोन्मुखैः षड्जसंवादिनी केका द्विधा भिन्ना शिखण्डिभिः उत्तम उत्तम मनोरमा भगिनी भवती इच्छति वा
आं महोदय प्रयत्नं करोमि। करोतु निश्चयेन। मनोभिरामः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्ना शिखण्डिभिः। उत्तमम्। द्विधा भिन्नः शिखण्डिभिः, द्विधा भिन्नः शिखण्डिभिः। यदा शकार अस्ति विसर्गस्य परे चेत् शकारस्य विसर्गस्य शकारादेशः। शिखण्डिभिः। हा, अनु महोदय वक्तुम् इच्छति चेत् वदतु। आं महोदय। मनोभिरामाः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्ज संवादिनिकेका द्विधा भिन्ना शिखण्डिभिः। उत्तम उत्तम। धन्यवादः महोदय। आशुतोष महोदय। मनोभिरामः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षडज संवादिनिः केका द्विधा भिन्ना शिखण्डिभिः। उत्तमम्। अन्नपूर्णा भगिनी। आं महोदय। मनोभिरामाः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्ना शिखण्डिभिः। षड्ज संवादिनीः केका विसर्गस्य उपद्मानीयः, विसर्गस्य जिह्वामूलीयः भवति। षड्जसंवादिनीः केका द्विधा भिन्ना शिखण्डिभिः। द्विधा भिन्ना शिखण्डिभिः द्विधा विसर्गस्य सकारः। द्विधा भिन्ना शिखण्डिभिः। उत्तमम्। अत्र मया न लिखितमस्ति यतोहि सत्त्वसन्धि अथवा जिह्वामूलीय उपद्मानीय किञ्चित् विकल्पेन आगच्छति। अत्र षड्जसंवादिनीः केका अत्र भवति। यदा वयम् उच्चारणं कुर्मः तत्र किञ्चित् निश्चयेन आगच्छेत् इति मम चिन्तनं। तादृशमेव भिन्नाः शिखण्डिभिः, यतोहि आकारान्त परे यदा अन्य कोऽपि स्वरः व्यञ्जनम् अस्ति, मृदुव्यञ्जनम् अस्ति चेत् विसर्गस्य लोपः भवेत्, परन्तु अत्र शकारः अस्ति चेत् अत्र उच्चारणं करणीयं। भिन्नाः शिखण्डिभिः। अस्तु, अन्य कोऽपि पठितुम् इच्छति वा? कोऽपि कापि वा? पठामि वा? भुवनेश्वरी भगिनी। भुवनेश्वरी। मनोभिरामाः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्ना शिखण्डिभिः। उत्तमम् उत्तमम्। आशा भगिनी। मनोभिरामाः शृण्वन्तौ रथनेमिस्वनो। रथनेमि नहीं है, देखिए थकार आधा नहीं है, पूरा है। रथनेमि, रथनेमि। रथनेमि स्वनोन्मुखैः स्वनोन्मुखैः रथनेमि स्वनोन्मुखैः। रथ नहीं है, रथ नहीं है, रथ। रथनेमि स्वनोन्मुखैः षट्संवादिनीः केका द्विधा भिन्ना शिखण्डिभिः। दीपक महोदय, भवान् पठितुम् इच्छति वा? आम् आम्। मनोभिरामाः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्नाः शिखण्डिभिः। उत्तमम्। अस्ति, अग्रिमं श्लोकं पश्यामः। मनोभिरामः शृण्वन्तौ तो सकार तस्य विसर्गस्य सकार भवति। हाँ, मनोभिरामः शृण्वन्तौ रथनेमिस्वनोन्मुखैः। द्या सकार सत्त्वसन्धि विसर्गस्य इति विकल्पेन आगच्छति। वयं यदा वयं लिखामः चेत् एतादृशं लेखितुम् अपि शक्नुमः, परन्तु यदा वयं श्लोकं पठामः, यथा स्तोत्रं पठामः, तद् निश्चयेन तस्य विसर्गस्य सत्त्वं वक्तव्यम् इति मम अभिप्रायः।
अस्तु। तथा मार्गे आदौ पवनः कथम् आसीत् इति तस्य विवरणं कृतम्। अनन्तरं मृगः, तस्य मयूराः, तेषां ध्वनिः सन्ति। अनन्तरं मार्गे हरिणमिथुनानि सन्ति, मृगमिथुनानि, कपल ऑफ डियर कपल, वॉट एवर इज सो ते कीदृशाः आसन्? So what Kavi is trying to tell is, when they are going to the ashrama, they are getting vivid shubha lakshanani. Mandaha vayuhu bhavati, tari sarvatra mayuraha kekaha kurvanti, एतानि शुभलक्षणानि सन्ति। अत्र मृगाः अपि मार्गे एव तिष्ठन्तः आसन् तस्मिन् समये यदा रथं गच्छति। परन्तु कीदृशाः ते आसन्? मृगमिथुनानि रथस्य ध्वनिं श्रुत्वा भीताः न आसन्, तेषां भयः नासीत्, परन्तु ते तस्य मार्गे एव स्थिताः रथं पश्यन्तः सन्ति। केन कारणेन? ते मृगाः जानन्ति यत् सुदक्षिणा दिलीपः किमपि तां हानिं न कुर्वन्ति। अनेन ते मृगाः न बिभ्यति, स्वस्य स्थानं न परित्यजति। अतः इदानीं ध्यानेन पश्यन्तु। इदानीं कविः किञ्चित् शृङ्गाररसस्य अपि आरम्भं क्रियते। अत्र मन्दः वायुवाति, मन्दसुगन्धितवायुवाति, अदानं मयूराः केकारं कुर्वन्ति। इदानीं मृगमिथुनानि अपि भवन्ति। कीदृशाः ते अद्य भवन्ति? अत्र यदा वयं श्लोकस्य अन्वयः अथवा अर्थं पश्यामः तर्हि परस्पराक्षिसादृश्यम् इत्युक्ते नृपः दिलीपः हरिणीं पश्यति, तेषां चक्षुषी पश्यन्ति, चक्षुषोः तस्य पत्नी सुदक्षिणायाः मेलनं सादृशं कथमस्ति इति चिन्तयति। He was looking for the similarity in the eyes of female deer. What is the similarity? How, as we say Mruganayani, we have the word called Mruganayani. So Sudakshina was a Mruganayani. So he was looking at the female deer to find out the sadrisham of their eyes with Sudakshina's eyes. And similarly, Sudakshina was looking at the male deers to find the sadrusham of their eyes with the eyes of Dileepa. Here it is not telling that they were directly looking at each other, but they were looking for the similarity in the eyes of Mrugaha or the deers. So gradually Shrungarasya agamanam api bhavati kinchit. Astu. परस्पराक्षिसादृश्यम् अदुरोञ्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। परस्पराक्षिसादृश्यम् अदुरोञ्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। परस्पराणाम् अक्षिसादृश्यम् इति तौ दंपती मृगेषु पश्यन्तौ गच्छतः। मृगानां मिथुनानि इत्युक्ते कपल्स, मृगानां मिथुनानि मार्गे इतस्ततः विराजन्ते स्म। परन्तु यदा तयोः रथं गच्छति, यदा रथं स्यन्दते तथा ध्वनिः भवति, तथापि ते भीताः न भवन्ति। केन कारणेन भीताः न भवन्ति? स्यात् इति दिलीपः
सुदक्षिणा दिलीपयोः किञ्चित् साम्यं सौम्य भाव आसीत्, क्रूर भावः नासीत्। अनेन कारणेन ते तेषां स्थाने एव तिष्ठन्तः रथम् अवलोकयन्ति इति अत्यस्य अर्थः। इदानीं पदच्छेदः वयं पश्यामः। परस्पराक्षिसादृश्यम् अदुरोञ्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। इतानि पदानि सन्ति। परस्पराक्षिसादृश्यम् अदुरोज्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। इदानीं पदद्वयम् अस्माभिः अध्यार्तव्यं। तौ जग्मतुः। परस्पर अधिकम अक्षि सवर्ण दीर्घ संधि। परस्पराक्षि सादृश्यम्। अदूर अधिकम उज्झित गुणादेशः। अदूर अधिकम उज्झित गुणादेशः। उज्झितम् इत्युक्ते त्यक्तम्, लेफ्ट। अदूर न दूर इत्युक्ते अदूर सामीप्यम्। स्यन्दन अबद्ध दृष्टिषु। संदनाबद्ध दृष्टिषु सवर्ण दीर्घ संधि। स्यन्दन अबद्ध दृष्टिषु स्यन्दनाबद्ध दृष्टिषु सवर्ण दीर्घ संधि। अस्तु। एतस्मिन् कोऽपि संशयः अस्ति वा? उञ्जित् इत्युक्ते का महोदय? किम्? उञ्जित् टू लेफ्ट, त्यक्तम्। लेफ्ट। So, in spite of the ratha going very in a high speed and generating a thunderous sound, the dear couples were sitting in their places only. They were not afraid of the ratha being going, and the two person were riding the ratha. It is like that. They were. We will come to that samasa padam. Adura is na dura. समीपे समीपे तिष्ठन्तः एव मार्गे समीपे एव तिष्ठन्ति ते मृगाः। अदूरं न गच्छति इत्युक्ते समीपे एव तिष्ठन्ति। न दूरम् अदूरं नञ् तत्पुरुष समासः। सुदक्षिणा दिलीपौ विश्वासकारणेन रथस्य मार्गसमीपे स्थितानि मृगद्वन्द्वानि आलोकितवन्तौ। तानि हरिणमिथुनानि कुतूहलात् रथं प्रति आसक्तलोचनाभ्यां पश्यन्ति स्म। अनिर्मेष दृष्ट्याम्। So without even blinking the eyes, they were continuously watching the ratha passing. The मृगाः। एतौ दम्पती मृगद्वन्द्वेषु स्वनेत्रसादृश्यं पश्यतः स्म। एवं पश्यन्तौ तौ अग्रे वसिष्ठस्य आश्रमं प्रति गतवन्तौ। यतोहि कानि पदानि किञ्चित् क्लिष्टानि इति प्रतिभाति, परन्तु यथा वयम् अर्थस्य अवगमनं कुर्मः क्लिष्टः न भवेयुः। परस्पर अक्षि सादृश्यम्। So when we break up the samasa padam, it will be easier for us to know the meaning of the entire thing. If I see paraspara akshi sadrusham, maybe it will be difficult to understand. Paraspara akshi sadrusham. Adura ujjita vartmasu. Adura, na dura, adura. Ujjita, to left or to leave. Vartva ityukte margah. Mragadvandveshu, the couples of deer. Pashyantau, vikshamanau, tau. Syandana baddha drashtishu. Nirnimesha, tau, mrugaha, te mrugaha, ratham, pashyantah smaha. Syandana abaddha drashtisu. Sandana abaddha drashtisu. So they were constantly watching without even blinking their eyes, the deer couples.
वनमार्गे रथः स्यन्दते. There is a visheshan or a peculiar why that Kavi has used as Syandanam in the previous and why here use it is Ratha. There are Syandate, it is to flow like water. Syandanam. So without jerking, they are cruising like in a very fast speed. वनमार्गे रथः स्यन्दते. रथमार्गस्य निकटे एव नैकानि मृगमिथुनानि दृश्यन्ते स्म. रथवेगात् तच्छब्दाद् वा अभीताः ते मृगाः कौतुकात् निर्निमेषदृष्ट्या without even blinking the eyes रथं वीक्षमाणाः आसन्. रथवेगात् अथवा तस्य शब्दात् वा अभीताः न भीताः ते मृगाः कौतुकात् निर्निमेषदृष्ट्या without even blinking their eyes ratham vikshamaanaha continuously looking towards the ratha. They were continuously looking towards the ratha without being afraid of the sound of the ratha. Sudakshina dilipau asmakam kamapi hanim na kurutah iti vishwasena rathamargasya samipe eva sthitva mrugamathanani tau dampati pashyanti sma. So they were so confident about the Sudakshina and Dilipa that they will not harm us, and accordingly we should not leave our places. So they were even the deers were so confident and was so like feeling protective by Dilipa and Sudakshina. Arthat Mugdha Prakrutayah ityukte innocent, guileless Mrugaha Tayoho Dampatyoho Saumyakriti Vilokya Vishrabdhaha ityukte Vishwattaha Santah. Vishrabdhaha Vishwastaha Santah. Santah Dhavatah Rathasya Samipyam na Parityajan. So they were they were so much unafraid and so much having faith. Pardon? Having faith. Itna Vishwas tha. Nirbhaya. But I was looking for some particular English word. Vishwastaha. I'm not getting the word, English word. Vishwastaha Santaha Dhavatah Rathasya Samipyam na Parityajam. So they were sitting or standing nearby of the running Ratham. So they were not going far away. The word would be assured. Assured. Thank you. Haranamitheneshu Anyonyasya Nayana Sadrishyam Avalokitavanto Sudakshina Dilipo. So they were looking, Dilipa and Sudakshina were looking for the similarity in the eyes of the deer couples. Sudakshina was looking at the eye of the male deer to find the simile of the similarity for the eyes of Dilipa, and Dilipa was looking at a female deer in the eyes of the female deer to find out the similarity in the between them and the eyes of his wife Sudakshina. Dilipaha harineshu patnyaha lochana samyam pashyan Sudakshina cha harineshu patyuhu lochana samyam pashyanti asi. Iti artha. Avagachanti va sarve? महोदय अन्य किमपि प्रश्नम् अस्ति चेत् पृच्छतु. कमपि वाक्यविश्लेषणं विभक्तिः कः प्रयतते? कोऽपि प्रयत्नं करोति वा? क्रियापदं जग्मतुः. प्रयत्नं करोमि महोदय. करोतु. परस्पराक्षि सादृश्यं द्वितीया विभक्ति
एकवचनम् हम्म। अधो रोञ्जित वर्त्मसु सप्तमी विभक्ति बहुवचनम् मृगद्वन्द्वेषु तृतीया विभक्ति पुनः एकवारं मृगद्वन्द्वेषु इति पदम् षष्ठी विभक्ति बहुवचनं शु कुत्र आगच्छति? मृगद्वन्द्वेषु फले फलयोः फलेषु तर्हि का विभक्ति भवति अत्र? प्रथमा विभक्ति फलं फले प्रथमा या द्वितीया फलं सप्तमी बहुवचनं फले फलयोः फलेषु सप्तमी बहुवचनं पश्यन्तौ क्रियापदं न पश्यन्तौ कृदन्तपदमस्ति कृदन्तपदं प्रथमा विभक्तौ द्विवचनं स्यन्दनाबद्धदृष्टिषु सप्तमी विभक्ति बहुवचनम् उत्तमं क्रियापदं वयम् अध्याहृतं तौ जग्मतुः इति क्रियापदं भवति तौ इति पदम् अपि अस्माभिः अध्याहृतम् अन्वयार्थं पश्यतु जग्मतुः क्रियापदं अस्य क्रियापदस्य अनुवृत्तिः भवति श्लोकात् अग्रिमः ये श्लोकः जायते तस्मात् अनुवृत्तिः भवति जग्मतुः तौ दंपती जग्मतुः संपूर्ण श्लोकस्य अर्थं वयं कुर्मः चेत् तौ दंपती वसिष्ठस्य आश्रमं जग्मतुः इति एतत् सर्वाणि पदानि अस्माभिः स्वीकृतव्यानि प्रथमा तौ अन्यथा पश्यन्तौ द्वितीया परस्पराक्षिसादृश्यम् इति द्वितीया सप्तमी अदुरोज्झितवर्त्मसु स्यन्दनाबद्धदृष्टिषु मृगद्वन्द्वेषु अत्र अन्वयार्थः पश्यामः अदुरोज्झितवर्त्मसु मार्गपार्श्वे स्यन्दमानस्य रथस्य समीपे आसीनेषु हरुणमिथुनेषु अदूर when we again will come back to the when we'll see the vyakarananshah so samipe यथा रथ स्यन्दते रथ सन्दते तस्य मार्गः अस्ति खलु तस्य मार्गस्य समीपे एव ते मृगाः तिष्ठन्तः सन्ति ते अन्य कुत्रापि न गच्छन्ति यत् भयात् अन्य कुत्रापि अन्तः न गच्छति परन्तु तत्रैव तिष्ठन्ति तेषां कोऽपि भयः नासीत् इति वक्तुं कविः वदति विश्वासकारणेन मार्गस्य समीपे एव विद्यमानः तेषु स्यन्दनाबद्धदृष्टिषु स्यन्दन अबद्धदृष्टिषु अनन्यदृष्ट्या रथम् एव आलोकमानेषु without blinking the eye निर्निमेषदृष्ट्या आलोक्यमानः निर्निमेषदृष्ट्या वीक्षमाणेषु रथं प्रति पश्यत्सु without blinking an eye they were constantly looking towards the ratham मृगद्वन्द्वेषु हरिणमिथुनेषु तौ सुदक्षिणादिलीपौ परस्पराक्षिसादृश्यम् अन्योन्यस्य नयनारूपताम् अन्योन्यं नेत्रयोः समानत्वम् पश्यन्तौ वीक्षमाणौ अवलोकयन्तौ जग्मतुः ययतुः गतवन्तौ इति अर्थम् एतस्मिन् कोऽपि सन्देहः अस्ति वा? नास्ति चेत् अग्रे पश्यामः। अत्र पश्यतु चित्रमाध्यमेन आकाङ्क्षः दृश्यमाना अस्ति जग्मतुः तौ इति प्रथमा विभक्तौ तौ जग्मतुः तौ इत्युक्ते सुदक्षिणा दिलीपौ जग्मतुः किं भूतौ अथवा किं कृतौ किं कृतं किं कुर्वन्तौ जग्मतुः पश्यन्तौ जग्मतुः सो
They were watching or they were looking and going. Idanim kim pashyantau jagmatuhu परस्पराक्षि सादृश्यं पश्यन्तौ तौ जग्मतुः. इदानीम् आश्रमं कुत्र पश्यति पश्यन्तौ तौ जग्मतुः. परस्पराक्षि सादृश्यं तौ पश्यन्ति पश्यतः, परन्तु कुत्र पश्यतः? मृगद्वन्द्वेषु तौ सादृश्यं पश्यतः गच्छन्तौ. पुनः विशेषणम् अस्ति मृगद्वन्द्वेषु. कीदृशेषु मृगद्वन्द्वेषु अदूरजितवर्त्मसु. पुनः स्यन्दन अबद्धदृष्टिषु मृगद्वन्द्वेषु परस्पराक्षिसादृश्यं पश्यन्तौ तौ जग्मतुः. अस्तु, अतः वयं पश्यामः आकाङ्क्षाक्रमः. तौ जग्मतुः. किं कुर्वन्तौ? पश्यन्तौ. किं पश्यन्तौ? परस्पराक्षि सादृश्यं पश्यन्तौ तौ जग्मतुः. केषु पश्यन्तौ तौ जग्मतुः? मृगद्वन्द्वेषु पश्यन्तौ तौ जग्मतुः. कीदृशेषु मृगद्वन्द्वेषु? स्यन्दनाबद्धदृष्टिषु. पुनः कीदृशेषु? अदूरोज्झितवर्त्मसु द्वन्द्वेषु परस्पराक्षि सादृश्यं पश्यन्तौ तौ दंपति जग्मतुः. इति अन्वयः. पश्यन्तु, अदूरोज्झितवर्त्मसु स्यन्दनाबद्धदृष्टिषु मृगद्वन्द्वेषु परस्पराक्षि सादृश्यं पश्यन्तौ तौ जग्मतुः. So where were they looking for the similarity? They were looking in the eyes of the Mrugat couples, the deer couples. How were the deer couples? They are now the describe Visheshana of the Mrugadvandvani. Aduro Jita Vartamasu Sendana Drashtishu Mrugadvandveshu. Because when you are using a Visheshana, Samana Vibhakti Vachanam Lingam Bhavati. So if the Mrugadvandveshu is in Saptami Bahuvachan, then they have all these particular Visheshanas will be all in Saptami Bahuvachana only. Okay. Now, Idanim Vyakaranushaha Samasascha. Aduro Jita Vartamasu. Aduram Unjitam Jitam Ityukte Tyaktam Vartma Yaihi Tani. It is a Bahuri Samasa. The entire thing is a Bahuri Samasa. Now we will again split Aduram Unjitam Vartmam Tyaktam Vartma Yaihi Tani Mrugadvandvani Teshu Bahuri Samasa. In that Adura Ityukte Nadura Nayatat Purushamasa Adura Ujjita Vartmasu. The word will be Pratipadikam will be Adura Ujjita Vartman iti Pratipadikam bhavati. Parantu asmin Pratipadikam Nakaranta na bhavati. Nakaranta bhavati parantu atra yatha shabda tasya parivartanam bhavati. Nakaranta Napunsak Linga Saptami Bahuvachanam. Yathohi Mrugadvandvam iti Napunsak Lingam asti ataha tasya Visheshanani api Napusankalinge bhavati. Syandana baddha drishtishu. Syandana Atra Aduram Unjitam Kimartham. It should be Duram Unjitam, right? Because they are not. No, Aduram, not so they were not leaving the Samipyam of the Marga in which the Ratham was going. Tattu Satyam. But that they are not Tyakta. Hello. So here it is not. Nani, Unjita is Tyaktam, but in this case, the Margam, what the Margam, the Ratha is going, they did not leave in that sense. So they didn't. So then why it is Tyaktam? Aduram Tyaktam. Aduram, I think Vartma.
Vartma tyaktam, not aduram tyaktam. So Vartma is a tyaktam. It's a thing. So they did not Vartma leave the means? marga. Vartma is marga. So Adura is just a place, which is a near or a far. So they did not leave the marga or the place near the road, and they went duram. They were aduram only. दूरं मार्ग इत्युक्ते मार्गस्य समीपे एव. हाँ, aduram margam margasya samipam eva. So rather than saying margasya samipe, he has used the word aduram unchitam. I think they were nearby and they did not leave that place. They continued to stay there. That is what is the meaning. Huh. Generally, what happens there, the deer are very bhita. They so even if there's something here or any listen to any some sound or a noise, they immediately try and run away. But in this case, the Kavi, that the special case is mentioned that they were so much confident about the Ratha and their travelers that they did not even leave their original place, and they stand there only, or they stand or sit in that place only, without even. Kavi has explained the Ratha Chakra going as Megha only. Yeah, that's right. Usmin shloke, यस्याद ध्वनिः यदा ध्वनिः अस्ति वर्षाकालिक मेघगर्जनम् इव तस्य ध्वनिः अस्ति, तथापि ते मृगाः मार्ग न त्यक्तः. स्यन्दनाबद्धदृष्टिषु स्यन्दन अबद्ध. Tyaktam is for the marga, right? So definitely for the marga. Margam tyaktva aduram tishtati. न गच्छति इति. इदानीम् आबद्ध दृष्टिः असमन्तात् सर्वतः बद्धा दृष्टिः. असमन्तात् बद्धा दृष्टिः कर्मधारय समासः. कीदृशी दृष्टिः? असमन्तात् सर्वतः बद्धा दृष्टिः कर्मधारय समासः. स्यन्दनाबद्ध दृष्टिषु स्यन्दने आबद्ध दृष्टिः तैः तानि तेषु. पुनः भौरिः समासः. इकारान्त नपुंसकलिंग सप्तमी बहुवचन. स्यन्दने एव वीक्षमाणौ तस्मात् स्थितिः तस्मात् तस्य दृष्टिः न अन्य स्थाने निवर्तिता इति. मृगद्वन्द्वेषु मृगाणां द्वन्द्वानि तेषु. षष्ठी तत्पुरुषः अकारान्त नपुंसकलिंग सप्तमी बहुवचनम्. परस्पराक्षि सादृश्यम. सादृश्यम इत्युक्ते सदृश प्लस श्यै प्रत्यय तद्धितान्त शब्दस्य सदृशस्य भावः. सादृश्यम इत्युक्ते सदृश प्लस श्यै इति कश्चित् तद्धित प्रत्यय सदृशस्य भावः. सदृशता इति वयं वदामः. सादृश्यम सदृशत्वं सदृशता रूपत्रयं भवति. अक्षि सादृश्यम अक्षिणाम सादृश्यम षष्ठी तत्पुरुष समास. किसका सादृश्यम? जिसको हम लोग बोले ना, आंखों का सदृश्यम. परस्पराक्षी परस्परयोः अक्षिणी इति षष्ठी तत्पुरुष. परस्पराक्ष सादृश्यम परस्परस्य अक्षि सादृश्यम षष्ठी तत्पुरुष. संपूर्ण पदम कारांत नपुंसकलिंग द्वितीय विभक्ति एकवचनम. सादृश्यम नपुंसकलिंगे भवति चेत् समस्त पदम नपुंसकलिंगे भवति. पश्यन्तौ दृश्य इति धातोः शत्रु प्रत्यय कारांत पुल्लिंग प्रथमा द्विवचनम. पश्यन् इति प्रथमा विभक्तो भवति. पश्यन् पश्यन्तौ पश्यन्तः. तौ दकारांत सर्वनाम शब्द तद शब्दः प्रथमा विभक्तौ द्विवचनम पुल्लिंग शब्द. जग्मतुः यथा पूर्वम् अस्माभिः दृष्टं. कमृ इति धातोः कर्तरि लिटि परस्मैपदिनः प्रथम पुरुष द्विवचन रूपम्.
अस्तु, पुनः एकवारं श्लोकस्य पारायणं कुर्मः। परस्पराक्षिसादृश्यम् अदुरोचितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। समयः अस्ति वा? एकं पुनः एक श्लोकं स्वीकुर्मः किम्? या भोजनसमयः अभवत्। भवतां विवक्षा किम् इच्छति भवन्तः सर्वे? पठितुम् इच्छामि। अन्य सर्वे श्लोकं कर्तुं शक्नुमः। भवतु महोदय। अस्तु, तर्हि 1:40 श्लोकः वयं पठामः। इदानीं पवनः विषये कविना उक्तं, ध्वनेः विषये कविना उक्तं, मयूराः केकारं कुर्वन्ति, पुनः मृगाः तत्र तिष्ठन्ति इत्यत्र भूमेः किं किम् अभवत् इति स वदति कविः। इदानीम् आकाशे कथं तस्य वर्णनम् अभूत् इति कविः वदति। सामान्यरूपे कविः प्रकृतेः सूक्ष्म यदा वयं विभागाः पश्यामः तस्य वर्णनं बहु उत्तमवर्णनं क्रियते। He has beautifully explained even the smallest part of the nature surrounding inside and outside when they were traveling towards the Vasishtha ashrama. So the first he started with the type of pavana, what type of pavana we'll have. Then the kekaravaha of the mayuraha, then mragaha किमपि न धावन्ति, तत्र इतस्ततः न गच्छन्ति। इदानीम् आकाशे दयमानाः सारसाः पङ्क्तिबद्धाः दयन्ते इति कविः वदति। कीदृशाः ते दृश्यन्ते इति तोरणसृजम् स्तम्भां तोरणसृजम्। तोरणसृजम् इत्युक्ते सृज इत्युक्ते माला, स्रक् सृजौ सृजः इति रूपाणि भवन्ति। स्रक् सृजौ सृजः, सृज इति जकारान्त स्त्रीलिङ्ग शब्द। तोरणबद्धः इति रूपमिति दृश्यते, परन्तु साधारणरूपेण वयं किं पश्यामः, यत् यदा तोरण कुत्रापि स्थाप्यते चेत् तस्य स्तम्भः भवति। द्वारे गृह बहिः द्वारे स्तम्भः भवति, पिलर्स्। परन्तु आकाशे स्तम्भः कुतः आगच्छति? परन्तु यदा ते सारसाः गच्छन्ति इति तोरणसदृशी इति भासते इति कविः वदति। यदा आकाशे एक पुष्पमाला गच्छन्ति तादृशम् एव इति दृश्यते, वर्णनं क्रियमाणः अस्ति। श्लोकस्य पारायणं कुर्मः। श्रेणीबन्धाद्वितन्वद्भिरस्तम्भां तोरणसृजं सारसैः कलनिर्ह्रादैः क्वचिदुन्नमिताननौ। श्रेणीबन्धाद्वितन्वद्भिरस्तम्भां तोरणसृजं सारसैः कलनिर्ह्रादैः क्वचिदुन्नमिताननौ। श्रेणीबन्धाद् वितन्वद्भिः अस्तम्भां तोरणसृजं सारसैः कलनिर्ह्रादैः क्वचित् उन्नमिताननौ। का अनुवदति? कः अनुवदति? अहम् अनुवदामि। श्रेणीबन्धात् वितन्वद्भिः। श्रेणीबन्धात् वितन्वद्भिः अस्तम्भां तोरणसृजम् सारसैः कलनिर्ह्रादैः निर्ह्रादैः क्वचित् उन्नमिताननौ।
क्वचित् उन्नमिताननौ। उत्तमम्। अन्य कोऽपि? मनोरमा भगिनी। आम् महोदय। हम आदौ वदामि, इदानीं भगिनी अनुवदतु। श्रेणीबन्धात् द्वितन्वद्भिः श्रेणिबन्धाभिः अस्तम्भान्तोरणस्रजम् अस्तम्भान्तोरणस्रजम् स्तम्भान्तोरणस्रजम् सारसैः कलनिर्ह्रादैः सारसैः कलनिर्ह्रादैः क्वचित् उन्नमिताननौ क्वचित् उन्नमिताननौ क्वचित् क्वचित् उन्नमिताननौ। अनु भगिनी भवती वदति वा? अनु भगिनी। आं महोदय। श्रेणीबन्धात् वितन्वद्भिः प्रस्ताभ्यां तोरणस्रजम् भ्यां नास्ति, अस्तम्भान्। प्रस्तम्भां तोरणस्रजम् सारसैः कालनिह्रादैः कालनै नास्ति, कलनिर्ह्रादैः। सारसैः कलनिह्रादैः क्वचिदुन्नमिताननौ। यदा पूर्वं एकवारं वदामि वा? हा वदतु। श्रेणीबन्धाद् वितन्वद्भिर्प्रस्तम्भां तोरणस्रजम् सारसैः कलनिर्ह्रादैः क्वचिदुन्नमिताननौ। यथा मया पूर्वमपि उक्तं, यदा वयं श्लोकं पठामः तर्हि सन्धेः ज्ञानम् आवश्यकम्। अत्र यथा अनुस्वारस्य परे यदा किमपि वर्गीयव्यञ्जनं भवति, तस्य वर्गस्य पञ्चमवर्णस्य उच्चारणं भवेत्। अत्र पश्यतु, अत्र मकारः अस्ति, तस्य मकारस्य अनुस्वार अभूत्, अनन्तरं तकार आगच्छति। तवर्गस्य पञ्चमवर्ण त थ द थ न। तर्हि अस्तम्भान्तोरणस्रजम्, अस्तम्भान्तोरणस्रजम्. So when we are breaking pad by pad, so you can say astambham, but when you are continuously speaking, astambhantoranasrajam. Okay, just keep it in mind. Astambhantoranasrajam. यदा च वर्ग अस्ति चेत् अस्तम्भाय चोरणस्रजम्, यत् तोरण न भवति, अस्तम्भाय चलति इति वक्तुं शक्नुमः। अस्तु। श्रेणीबन्धान् वितद्वद्भिः रस्तम्भान्तोरणस्रजम् सारसैः कलनिर्ह्रादैः क्वचिदुन्नमिताननौ। अत्र पदच्छेदः श्रेणीबन्धात् वितन्वद्भिः अस्तम्भां तोरणस्रजम् सारसैः कलनिर्ह्रादैः क्वचित् उन्नमिताननौ। उन्नमिताननौ, उन्नमिताननौ इत्युक्ते सुदक्षिणादिलिपौ। सन्धिः पश्यामः। श्रेणीबन्धात् अधिकं वितन्वद्भिः, जश्त्वसन्धि, दकार भवति, तकारस्य दकार आगच्छति। श्रेणीबन्धात् वितन्वद्भिः इति लिखितमस्ति, परन्तु अत्र श्रेणीबन्धात् वितन्वद्भिः जश्त्वसन्धि। वितन्वद्भिः अधिकम् अस्तम्भात्, अस्तम्भां विसर्गस्य रेफादेश। वितन्वद्भिरस्तम्भाम्, अत्र रेफ दृश्यमाना अस्ति खलु। वितन्वद्भिः अस्तम्भां विसर्गस्य रेफादेशः। पुनः क्वचित् अधिकम् उन्नमिताननौ, क्वचित् दकार दृश्यते, तकारस्य दकार जायते। क्वचित् अधिकम् उन्नमिताननौ। उन्नमिताननौ अपि तस्मिन् अपि सन्धिः अस्ति, उत्मिताननौ। उत् अधिकं
मित तकार मकारस्य नकार भवति उन्नमिताननौ अनुस्वार संधि। सामान्यार्थः कुत्रचित् प्रदेशे पंक्तिं बद्ध्वा या मया इदानीमेव ज्ञापितं यदा सारसः डयन्ते तस्मिन् समये किं भवति एका पंक्त्यां ते गच्छन्ति खलु। एतस्य कारणमपि अस्ति। व्याकरणदृष्ट्या यदि वयं पश्यामः आदौ प्रथमश्रेणीं ये सारसः गच्छति तथा एक अन्तिमः यः सारसः अस्ति तयोः कष्टं बृहत्तरः भवति। तस्य भारः यथातः तयोः प्रयत्नः बृहत्तरः भवति। मध्ये ये सारसः या ये पक्षिणः सन्ति तेषां प्रयत्नः तेषां किञ्चित् न्यूनः भवति। परन्तु पक्षिषु किं भवति यदा ये अग्रे गच्छति अनन्तरं कश्चित् कालान्तरं ये पृष्ठतः पक्षी अग्रे आगच्छति अग्रतः पक्षी पृष्ठतः आगच्छति परन्तु श्रेणी भग्ना न भवति। So when we are saying that the birds are flying in a particular formation, we can see the person or the bird who is controlling the entire formation, who is going in the front, and the birds who is flying in the end are responsible to keep the entire formation in hand, right? In particular. So in this formation also, the bird who is flying at the front and the flying at the back has the maximum of the shramaha, parishramaha. And accordingly, what they do is gradually they change the places. So the bird who is flying in the front gradually take back the backside, and the bird is flying in the backside gradually comes to the middle side, and gradually they change the places, but the entire formation is not changed. So in that way they can fly to the miles and miles, thousands of miles we can say, without being tired. So see the minute details that Kalidas has described. किमर्थं कालिदासस्य उपमा इति विख्याता। श्रेणीबद्धात् ते गच्छन्ति परन्तु कीदृश दृश्यन्ते तोरणसृजं दा आकाशे एक माला इति भवति इति रूपेण ते दृश्यन्ते, परन्तु आकाशे तो स्तम्भाः न भवति। यदा सामान्य वयं तोरणं स्थापयामः गृहात् बहिः स्थाने स्तम्भः भवेयुः, परन्तु आकाशे कुतः स्तम्भः आगच्छति? अनेन कविः उत्प्रेक्ष्यते यदा तस्य गेस्टिमेशन् करोति यत् आकाशे डयमानाः अस्तम्भाः तोरणसृजं तादृशं तेन बद्धात् ते सारसाः गच्छन्ति दयन्ते तेषां कलनिर्हादैः. So by hearing their chirping, so for some time that they are not getting the sarasa throughout the marga, so kvachit iti padasya prayogah. Sometimes when they hear the noise of the chirping of the sarasa, they just lift their head and unnamitananau bhutva te pashyantau. सारसा पक्षिणः पश्यन्तौ तौ दंपति गच्छतः इति कवेः कल्पना। अत्र श्रेणीबन्धात् वितन्वद्भिः अस्तम्भां तोरणसृजं सारसैः कलनिर्हरादैः क्वचित् उन्नमिताननौ। अस्तु, तथा सामान्यार्थः मया अत्र लिखितं। कुत्रचित् प्रदेशे पंक्तिं बद्ध्वा गच्छतः स्तम्भरहितां
बहिर्द्वारमालां तोरणसृजाम् इत्युक्ते बहिर्द्वारमालाम् इव दृश्यमानान् मधुरशब्दं कुर्वाणान् सारसान् वीक्षितुं मुखम् उपरि उन्नमिताननौ मुखम् उपरि कृतवन्तौ सुदक्षिणादिलीपौ गुरोः वसिष्ठस्य आश्रमं प्रति गतवन्तौ. So they are not getting the sarasa throughout their journey. Sometimes when they hear the chirping of the sarasa bird, they just look upwards and they see that they are flying in a particular formation. This is the simple artha of the shloka. Gagane baddhapanktayah sarasah dayanti sma. Kujatam dayamanam sarasanam आरचित क्रमः स्तंभरहित तोरणमाल्यम इव उत्प्रेक्ष्यते अत्र. So the Kavi is guessing that regarding this Torana Mala, that formation is just like a mala, Torana Mala, without the pillars in the sky. Sarasaha adhara stambhena vira Torana Mala iva pankti rupena drishyante sma. Saras panktihi vilokayitum उपरि कृतवदनौ क्वचित् मुखरी उपरि मुखम उपरि कृत्वा पश्यन्तौ तौ दंपति ययतुः जगमतुः. So for some time when they hear the chirping of the birds, they lift their head up and they see the birds flying. Okay. अस्मिन् सन्दर्भे प्रश्नः अस्ति वा? पदानां विषये वयम् अग्रे पश्यामः. English meaning: occasionally they raise their heads, attracted by the cranes uttering sweet notes and forming as it were as they flew in a row, a gateway of garland unsupported by the posts. In other words, they also enjoyed the daylight sight of the cranes flying above in an arch formation, making beautiful sounds. अत्र वाक्यविश्लेषणं तथा विभक्तयः पश्यामः. जग्मतुः इति अस्माभिः अध्याहृतं. प्रथमाविभक्तौ तौ इति अध्याहृतम्. उन्नमिताननौ स्य पदस्य विशेषणं. द्वितीया तोरणसृजम् अस्तम्भाम्. स्तम्भाम् इति भवेत्. अस्तंभाम. तृतीया वितन्वद्भिः सारसैः कलनिर्ह्रादैः. वितन्वद्भिः इत्युक्ते कुर्वद्भिः, the one who is doing something, they are forming a pankti. So vitanvadbhi, that they are making the formation of a pankti. So vitanvadbhi is kurvadbhi. Kurvadbhi sarasaihi kalanirhadehi panchimi shreni bandhat avyayam kvachit. Idanim अन्वयार्थः पश्यामः. What is kalanirhadaihi? Kalarava, tasya sounds. Okay. Nirhrada is dhvani. Kvachit ityukte kutrachit. Shreni bandhat akashe pankti bandhat. Astambham आधार स्तंभ रहिताम. अस्तंभाम न स्तंभः अस्तंभः. तोरणसृजं बहिर्द्वारस्य मालाम. वितन्वद्भिः कुर्वद्भिः कलनिर्ह्रादैः मधुरं कुजद्भिः कलरवध्वनियुक्तैः. सारसैः, सारस इति नाम्ना पक्षिभिः पक्षिविशेषैः. Sarasa ityukte cranes. It's a special, there are some different types of cranes, and Sarasa is a special crane found in India and Southeast Asia. Unnamitananau. Sarasah samuham drashtum udvikshantau. Upari vikshantau. Mukham udvikritau tau jagmatuhu. Astu. Tanim चित्रमाध्यमेन पश्यामः. जग्मतुः
कौ जग्मतुः, तौ दंपती जग्मतुः। कथं भूतो जग्मतुः, उन्नत उन्मित आननौ इति, उन्नमिताननौ जग्मतुः। So by lifting their heads they were going. Now हेतुः वितन्वद्भिः, कर्म किं किं कर्तुं किं पश्यन्तौ तो जग्मतुः, तोरणस्रजम् अस्तम्भां श्रेणीबद्धात् इति विशेषणानि सन्ति। श्रेणीबद्धात् इति हेतुः किं कृत्वा तस्य गमनं भवति। कैः वितन्वद्भिः सारसैः, सारसैः कीदृशैः सारसैः, कलनिर्ह्लादैः सारसैः। आकांक्षाक्रमः पश्यामः। तौ जग्मतुः, कथं भूतो जग्मतुः, उन्नमिताननौ जग्मतुः। कैः उन्नमिताननौ, सारसैः उन्नमिताननौ। कीदृशैः सारसैः, कलनिर्ह्लादैः सारसैः। पुनः कीदृशैः सारसैः, वितन्वद्भिः सारसैः। कां वितन्वद्भिः, तोरणसृजं, कुर्वद्भिः, वितन्वद्भिः यथा उक्तं, कुर्वद्भिः। So they were forming a toranamala, it is as we say. कां वितन्वद्भिः, तोरणसृजं वितन्वद्भिः। कीदृशीं तोरणसृजम्, अस्तम्भां, without any pillars, अस्तम्भां तोरणसृजां वितन्वद्भिः सारसैः तौ करणम् अस्ति। कस्मात् हेतोः वितन्वद्भिः, श्रेणीबन्धात्। So they were doing that torana formation for what? Shrenibandhat. So they wanted to form a particular formation, particular pattern or a shreni, and for that they were making all these formations. So sampurnam anvayam katham bhavati, क्वचित् श्रेणीबन्धात् अस्तम्भां तोरणसृजं वितन्वद्भिः कलनिर्ह्लादैः सारसैः उन्नमिताननौ तौ जग्मतुः। क्वचित् इत्युक्ते sometimes, not the entire, throughout their entire mark. श्रेणीबद्धात् अस्तम्भां तोरणसृजं वितन्वद्भिः कलनिर्ह्लादैः सारसैः उन्नमिताननौ तौ जग्मतुः। वितन्वद्भिः अर्थं किं? कुर्वद्भिः, करने वाले, करने वाले। कुर्वद्भिः। अत्र व्याकरणंशः पश्यामः। श्रेणीबन्धात्, श्रेण्याः बन्धः, श्रेणीबन्धः तस्मात्, षष्ठी तत्पुरुष। So forming a particular row, श्रेणीबन्धात् श्रेण्याः बन्धः, श्रेणीबन्धः तस्मात्, षष्ठी तत्पुरुषः। कारान्त पुल्लिंग पंचमी एकवचन। अस्तम्भां, न विद्यते स्तम्भः यस्याः सा, अस्तम्भा ताम्, न विद्यते स्तम्भः यस्याः सा, अस्तम्भा ताम्। आकारान्त स्त्रीलिंग द्वितीया एकवचन। नय बहुव्रीहि समासः स्यात्। तोरणसृजं, स्रक स्रज, स्रज इत्यु जकारान्त स्त्रीलिङ्गपदं, स्रक अथवा स्रग, स्रजौ, स्रजं, स्रजः इति भवति। सृज इति पदानि अत्र उल्लिखितानि, पदम् इति उल्लिखितमस्ति। A wreath of flowers worn over four heads, a garland or mala, whatever. तस्य प्रथम विभक्तौ स्रक स्रजौ स्रजः, द्वितीया स्रजं स्रजौ स्रजः। फर्स्ट एंड सेकंड विभक्ति रूपाणि कथं भवति इति अत्र उल्लिखितमस्ति। अत्र स्रक अपि भवति, स्रग अपि भवति। यदा जष्ट्वं भवति चेत् स्रग अपि भवति। तोरणसृजं, ये वणिक की तरह चल, हाँ, लेकिन वणिक वो पुल्लिंग शब्द है, ये यहाँ पर स्त्रीलिंग शब्द है।
अस्तु तोरणस्यजं तोरणस्य अथवा तोरणे स्रक ताम तोरणसृजम चकारांत स्त्रीलिंग शब्द द्वितीय विभक्ति एकवचन कल निर्हरादैः कलह निर्ह्रादः येषां ते कल निर्ह्रादाः तैः बहुव्रीहि समासः. So we are not talking about the chirping only. We are talking about the birds who are chirping. So that's why it is bahuri samasa. Had it been only chirping, so kalaha nirhada is like just karmadhara samasa. But the birds who are chirping, kala nirhadaha taihi. Unnamitananau. Unnamite anane yabhyam tau. Pradiprahuhi samasa. So again, we are not talking about just the heads. We are just talking about the person or the two persons who are having their heads up and looking at the sky. Unnamite anane yabhyam tau pradiprahurihi samasa karanta pullinga prathama vivachanam. Unnamitanana iti shabdah bhavati. Pratipadikam. अत्र कृदन्तपदम् अपि अस्ति वितन्वद्भिः वि इति उपसर्गेण सह तनु विस्तारे इति धातोः शत्रुप्रत्ययः भवति. विशेषेण तनोति इति वितनोति इति रूपम्. विशेषेण तनोति तनोति is to spread. So विशेषेण तनोति विशेष प्रकारेण तनोति इति वितनोति. तस्य शत्रुप्रत्ययः वितन्वत् इति प्रातिपदिकं वितन्वन् वितन्वतौ वितन्वतः तस्य तृतीया विभक्ति. अस्तु कोऽपि सन्देहः अस्ति वा या समापयामः? महोदय श्रेणीबन्धात् अस्ति तत्र पञ्चमी किमर्थम् आगच्छति तत्र हेतोः किमर्थं ते कार्यं कुर्वन्ति कलरवः आगच्छति श्रेणी नो मतलब जो श्रेणी बना कीदृशैः हुआ है सारसैः हम लोग सबसे पहले सारस कीदृशैः सारसैः तो उसमें बोला जो सारस हैं वो जो कलरव करते हैं वो जो कलरव करते हैं. बाद में पंक्तिबद्धात् इसमें वितन्वद् भी जो शब्द है वो कर्तृ भी ही वो शब्द है. जो शब्द है वो काम कर रहे हैं. वो क्या कर रहे हैं? वो श्रेणी बंध कर रहे हैं. वो इसका हेतु क्या है? वो श्रेणी बंधात् वितन्वद् भी ही वो एक श्रेणी का पर्टिकुलर फॉर्मेशन करने के लिए वो कार्यरत हैं. और वो ऐसे सारस वो डयमाना वो कलरव करते हैं. उसको देखने के लिए दिलीप और सुदक्षिणा ने ऊपर मुख किया. वो अर्थ है इसका. अच्छा फॉर्मेशन से है. फॉर्मेशन इसीलिए वितन्वद् भी शब्द है ना. वितन्वद् भी मतलब सारस उस श्रेणी में से बाहर निकल रहे हैं और फिर नहीं सारस नहीं लेगा. सारस तो अपनी जगह ही चल रहा है. लेकिन वो कैसे सारस थे पक्षी थे उसका विशेषण है वितन्वद् भी. अब वितन्वद् भी वो एक कर्तृ भी ही जैसा है. कुर्वद् भी कहते हम लोग करें. कुर्वद् शब्द वो कैसे चेंज फॉर्मेशन चेंज कर रहे हैं. मैंने जैसे अभी बताया कि आगे वाला पीछे आ जाता है और धीरे धीरे करके वो लोग का फॉर्मेशन चेंज नहीं होता है. लेकिन पक्षी चेंज किसकी जगह चेंज होती रहती है. तो वो फॉर्मेशन चेंज नहीं होता लेकिन अपनी जगह चेंज करते रहते कंटिन्यूअसली. तो वो श्रेणी बंध में है. श्रेणी उसको फॉर्मेशन करना है लेकिन वो लोग तो पंक्ति अपनी अपनी चेंज करते रहते हैं. अपनी फॉर्मेशन चेंज करते रहते हैं. लेकिन वही चमत्कार लगा क्योंकि ना उन्होंने पंचमी यूज किया तो इसकी वजह से कारण क्या था. मतलब जो पंचमी सिर्फ उसमें नहीं आती. केन कारणेन वो भी हो सकता है. कस्मात हेतु हो वो भी हो सकता है. कारण दिखाए यहाँ पर कि वो लोग क्या कर करता है. हाँ वो लोग हम लोग पंचमी यूज करते हैं ना उसमें कस्मात कारण वो भी हम लोग कारण अपना हेतु दिखाने के लिए हम लोग तृतीया भी यूज करते हैं. पंचमी भी यूज करते हैं. केन कारणेन भी भवति कस्मात् कारणात् भी भवति.
सिमिलरली हेतु शब्द भी है, केन हमें हेतुना लग रहा था अथवा कि वेतनवद भी ही है, तो वो एक श्रेणी के लिए भी यूज हो रहा है और इधर कलरव के लिए भी हाँ, प्रयोग वो हो तो रहा है, उसका ऐसा लगा। विशेषण है। वो कैसे सारस थे, वो जो है वो सबसे पहले तो वो कलरव कर रहे थे, और बाद में जो है वो वितनवत भी शब्द है उसको प्रयोग किया कि वो करते हुए, मतलब श्रेणी बंद, वो उसका मेन फोकस क्या था कि वो श्रेणी टूटनी नहीं चाहिए, श्रेणी का फॉर्मेशन हमेशा होना चाहिए, तो वो उसमें कार्यरत थे। तो कुर्वत भी, वतनवत भी मतलब कुर्वत भी, श्रेणी को कंटिन्यूअसली फॉर्मेशन में रखते हुए वो अपनी अपनी जगह चेंज करते हुए वो जा रहे थे, और ऊपर में चर्पिंग करते रहे थे। जा रहे थे मतलब उड़ रहे थे इन द सेंस। बहुत सुंदर, धन्यवाद महोदय। धन्यवाद। अन्य कोऽपि प्रश्नः? नास्ति चेत् हा वदतु भगिनि। धन्यवाद। अस्तु, तर्हि वर्गस्य समापनं कुर्मः। धन्यवादः।